ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरसहस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवय धन्वन्तरये अमृतकरशहस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवय धन्वन्तरये सर्वमयविनाशनाय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्दरये अमृतकलशहस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्धरये अमृतकलशहस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये हस्ताय अमृतकलशहस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्दरये अमृतकलस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्दरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलस्य हस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य वा हस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य वा वा हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये हस्ताय सर्वमय विनाशनाय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये हस्ताय सर्वमय विनाशनाय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलस्य हस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनाय त्रैरोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरसहस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरशहस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे श्री नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरसहस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरशहस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवय धन्वन्तरये सर्वमयविनाशनाय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलस्य हस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरसहस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरशहस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्दरये अमृतकलशहस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्धरये अमृतकरशहस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्दरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्दरये सर्वमयविनाशनाय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवय धन्वन्तरये अमृतकलशहस्ताय सर्वमयविनाशनाय त्रैरोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुधेवय धन्वन्तरये अमृतकरशहस्ताय सर्वमयविनाशनाय त्रैरोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरसहस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्दरये अमृतकरशहस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरसहस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरशहस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलस्य हस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्धरये अमृतकलशहस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्दरये अमृतकरशहस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलस्य हस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरशहस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरसहस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरशहस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलस्य हस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरसहस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये सर्वमयविनाशनाय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्दरये अमृतकरस्य हस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्दरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वमयविनाशनाय त्रैरोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वमयविनाशनाय त्रैरोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्दरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय शा> सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरशहस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्दरये अमृतकलस्य सर्वमयविनाशनाय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्दरये अमृतकलस्य सर्वमयविनाशनाय सर्वमयविनाशनायत्रैरोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलस्य हस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्धरये अमृतकलस्य हस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनाय त्रैरोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्दरये अमृतकलशहस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्धरये अमृतकलशहस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलस्य हस्ताय सर्वमयविनाशनाय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनाय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये सर्वमयविनाशनाय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलस्य हस्ताय सर्वमयविनाशनाय त्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरशहस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय वासुदेवय धन्वन्दरये अमृतकलशहस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरस्य हस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवय धन्वन्तरये अमृतकरसहस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकरशहस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवय धन्वन्तरये सर्वमयविनाशनाय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय वासुदेवय धन्वन्दरये सर्वमयविनाशनाय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवय धन्वन्तरये अमृतकरसहस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे स्वाहा ॐ नमो भगवते वासुदेवाय धन्वन्दरये अमृतकरशहस्ताय सर्वमयविनाशनायत्रैदोक्यनादाय श्रीमहाविष्णवे नमः